मत्पक्षतः मास्तु अस्माकं प्रतिस्पर्धिनः यत्र कुत्रापि जिज्ञासामातन्वते यत् किमपि प्रष्टुमिच्छन्ति तदपि अत्र प्रष्टुं शक्नुवन्ति। एतन्नास्ति औपचारिकतया नास्ति, निरन्तरमेव अस्माभिः इदमेव करणीयमिति। ततः पूर्वं यदि कस्यापि मनसि प्रश्नः वर्तते, इतः अग्रिमेष्वपि सर्गेषु पूर्वतनेषु अपि सर्गेषु यदि काचन पृच्छा वर्तते, किञ्चित् प्रष्टुमिच्छन्ति, अहं प्रथमदिवसे सायम् उक्तवानप्यभुवं प्रश्नाः कर्तव्याः। यदि अस्ति वदन्तु, नो चेत् कुतः किम् अनुशीलनीयं पाठनीयमिति तदपि वदन्तु। इदानीं किं कश्चित् पृच्छति? मम तु उभयपक्षतः वर्तते। विद्यार्थिनः पृच्छेयुः इति प्रेरयामि, न पृच्छन्ति चेत् अहं पृच्छामि। अतः सुरक्षितः उपायः मामेव प्रश्नान् पृच्छन्तु इति। अस्तु, 13 सर्गः इदानीं प्रारब्धः। कियन्तः श्लोकाः अभूवन्? किंचित एक मानो जहाँ मैं बैठता हूँ ना, डिस्टेंस साइड पे या इधर करके वो मुझे विजन में थोड़ा इदानीं एवं सारस्तु परिचितः। अहं मुख्य प्रमुखश्लोकान्, यतोहि 13 सर्गस्य सारः अयोध्यां प्रति रामस्य प्रत्यागमनं वर्तते। तत्रापि प्रमुखः अंशः विमानद्वारा सुपर्याप्तं स्वरः। मध्ये मध्ये यात्रा मध्ये मार्गं तथा पश्यन्ति अस्माभिः एतद् अत्र कृतमासीत्, अत्र अयं मुनिः अभूत्, एतादृशाः प्रसङ्गाः मध्ये मध्ये आगमिष्यन्ति। श्रीरामः पूर्वस्मरणं करोति, सीतां प्रति वदति, एतत् स्मर्यते अस्माभिः एतत् कृतमासीत्, अयमत्र मुनिः अभूत्, इदानीं कष्टमागतमासीत्, एतादृशाः प्रसङ्गाः अत्र भविष्यन्ति। अपि च विमानयात्रायाः कालिदासस्य प्रतिभावैलक्षण्यमपि द्रष्टुं शक्यते। मम भाषया इतोपि सारल्यम् अपेक्ष्यते, सर्वे अवबुध्यन्ते, अवबोधः सर्वेषां सुकरः खलु। दण्डकादि प्रत्यागमनमिति स्वरः कस्य अस्तु तेषाम् अस्ति। इतः पूर्वसर्गस्य यदि एकशब्देन प्रश्नः क्रियते तदानीं सर्गस्य कथा की वर्ड बीजबिन्दुः कः वर्तते? रावणवधः। अस्य कृते एव सरल उपायः। प्रायः कस्यापि सर्गस्य अन्ते, कस्यापि अध्यायस्य अन्ते यद् वचनं प्रदीयते तद् वचनं केन नाम्ना व्यपदिश्यते? पुष्पिका। जानन्ति खलु? पुष्पिकायां वस्तुतः सर्वमपि सारसर्वस्वं सन्निहितं भवति। न केवलम् अत्र महाकाव्यस्य विषये वदामि, कस्यापि सन्दर्भे यदि अस्माभिः अस्माकं बुद्धिवैभवं तथा भगवता प्रदत्तं अस्ति, अस्माकं चिन्तनशैली कीदृशी स्यात्। यथा चित्रम् अस्माकं गृह्यते, इदानीं तु एतत् सर्वम् आगतम्, इतः पूर्वं कैमरा यद् भवति स्म तत्र सर्वप्रथमम् एतावन् मात्रं नेगेटिव् भवति स्म। नो चेत् गृहस्थाः जनाः प्रष्टव्याः, ये वृद्धाः अथवा ज्येष्ठाः सन्ति। तदनन्तरम् अस्माकं मनसि कस्यापि विषयवस्तुनः छविः तथैव सूक्ष्मरूपेण स्यात्।
यदा यदा अपेक्षितं पासपोर्ट साइज यदा अपेक्षितं पोस्ट कार्ड साइज यदा अपेक्षितं पेंटिंग साइज किमपि कर्तुं शक्यते न वा तथैव अस्माकं मन्त्रशक्तिरपि तथा वर्तते बृहत् मन्त्रस्य अभ्यासात् पूर्वं बीजमन्त्राः प्रदीयन्ते कस्मात् बीजमन्त्राः प्राप्ते समये तथैव फलन्ति स्वयमेव च आत्मनः शक्तिं प्रति आकर्षन्ति अस्तु इत दण्डगात् प्रत्यागमनम् इति पुस्तकं सर्वेषां हस्ते वर्तते एव अत्र अथात्मनः शब्दगुणं गुणज्ञः पदं विमानेन विगाहमानः रत्नाकरं वीक्ष्य मिथः सजायां रामाभिधानो हरिरित्युवाच उपजाति छन्दः इन्द्रवज्रा अपि च उपेन्द्रवज्रा उभयोर्पि लक्षणं सम्यक् अस्ति उपजातयस्ते परन्तु इन्द्रवज्रायाः लक्षणं यदि तौ ज गौ ग तौ तकारः तगणः तगणः जगणः गुरुद्वयम् अन्ते यदि गुरुद्वयं चेत् भवति इन्द्रवज्रा त्रयोदशो नाम हिसर्ग एषः इदानीं वचनद्वयम् इन्द्रवज्रायाम् उक्तं मया अथ आत्मनः सर्वप्रथमं वद्यस्य अथ तदनन्तरं पूर्वप्रसङ्गात् इदानीं प्रारम्भः क्रियते अथ आत्मनः शब्दगुणं गुणज्ञः पदं विमानेन विगाहमानः रत्नाकरं वीक्ष्य मिथः सजायां रामाभिधानो हरिरित्युवाच हरिः इति उवाच हरिः इति संधि हरिः इति हरिरिति विसर्गस्य किं ऋत्व रेफः इति उवाच इत्यत्र कः संधि जनसंधि अस्तु अस्य किं मूलं हरिः उवाच किम उवाच इति उवाच इति किम उवाच अग्रे लिखितं रत्नाकरं वीक्ष्य रत्नाकरः नाम समुद्रस्य संज्ञा वर्तते यद्यपि व्युत्पत्ति द्वारा भी कर्तुं शक्यते प्रतिशब्दम् अस्माभिः पक्षद्वयं भवति व्युत्पत्ति निमित्तं च प्रवृत्ति निमित्तं च अस्मिन् विषये प्रायः चर्चा श्रुता न वा येन माध्यमेन शब्दानाम् उत्पत्तिः भवति व्याकरणदृष्ट्या यदा अस्माभिः चिन्त्यते शब्दस्य उत्पत्तिपक्षः वर्तते यस्मिन् अर्थे यस्मिन् सन्दर्भे यस्मिन् प्रसंगे च सोऽयं शब्दः प्रयुज्यते सोऽयं प्रवृत्तिपक्षः महाभाष्ये सर्वमेतद् बीजरूपेण निबद्धमस्ति सर्वे साहित्यिकाः मीमांसकाः सर्वे शास्त्रकाराः अमुं विचारं सम्यक् अनुसरन्ति इति यथा पंकज शब्दः कस्मिन् अर्थे प्रसिद्धः कमलमिति परन्तु पंकज शब्दस्य यदा व्युत्पत्ति अहं प्रायशः कक्षायां ये विद्यार्थिनः सन्ति नो चेत् ये अन्येपि आगताः सन्ति अहं प्रायशः वदामि एतं शब्दमादाय ऑपरेशन थिएटर मध्ये प्रविशेम ऑपरेशन थिएटर इत्युक्ते व्युत्पत्ति ऑपरेशन थिएटर इत्युक्ते व्याकरणशास्त्रं गहनातिगहनं सूक्ष्मं सम्यक् विश्लेषणं विधाय पुनः संयोजनं नाम व्याकरण शास्त्र कृते ऑपरेशन थिएटर अस्माकम् आचार्यैः पदं न प्रदत्तमस्ति परन्तु यदा वयं साहित्यिकाः रूपकं प्रविशामः यदा उपमां प्रविशामः तदा सम्यक् लक्षणशक्ति द्वारा ज्ञातुं शक्यते एतदस्ति प्रायशः वदामि सामान्य अभिधा लक्षण विषये सामान्य प्रसंगः सर्वैः ज्ञातः वर्तते एकं वाक्यं परंपरया अहं वदामि जयपुरे अभवन् तदापि एतदुच्यते स्म पुनः वदामि खिड़कियां खोल के बैठा करो ताजी हवा भी आएगी और रोशनी भी आएगी इदं मम वचनं किं वाच्यार्थमात्रेण गृह्यते अथवा यत् अहं वक्तुम् इच्छामि सोऽयम् अर्थः गृहीतः सर्वैः खिड़कियां खोल के बैठिए इति खिड़की शब्दः न केवलं कर्ण अपितु कर्णौ मस्तिष्क केवलं मस्तिष्कमात्रम् अथवा हृदयमपि मनोमस्तिष्कमागतं खिड़कियां खोल के बैठिए हवा भी आएगी और रोशनी भी आएगी रोशनी इत्युक्ते ज्ञानम हवा इत्युक्ते
प्रत्यग्रता, प्रत्यग्रता नाम रिफ्रेश, टू बी रिफ्रेश। मम शैलीं सर्वे सम्यक् कष्टं तु नानुभूयते। यथा कंप्यूटर मध्ये भवति F5 कार्यक्रमप्रारम्भात् पूर्वं किं क्रियते, तथैव वयं यदपि कर्तुम् अत्र उपविष्टाः स्मः, अस्माकं मनोमस्तिष्के किं कर्तव्यं, प्रथमं अस्माकं अनेन वयं सिद्धाः भवामः। अस्तु, उवाच, उवाच इत्युक्ते अहं शब्दविश्लेषणम् अनन्तरं करिष्यामि। अवदत्, अकथयत्, कः अकथयत्, हरि अकथयत्। किं वीक्ष्य, रत्नाकरं वीक्ष्य जायाम् उवाच, जायाम् उवाच, रत्नाकरं वीक्ष्य, रत्नाकर इति कर्मपदं, परन्तु तत् क्रिया कुत्र वर्तते, वीक्ष्य। उवाच कां प्रति उवाच, जायां, जाया नाम सीतां, पत्नीमिति। मिथः इत्युक्ते परस्परम्, अन्योन्यम्, अन्योन्य इत्युक्ते केवलं वचनमात्रं नास्ति, अपि तु संवादमात्रं प्रारभ्यते इत्र। अथ आत्मनः शब्दगुणं गुणज्ञः पदं विवाहेन विगाहमानः, विगाहमानः इत्युक्ते गच्छन्, प्रवर्तमानः, विपूर्वक गाहु विलोडने धातु, अनन्तरं शानच् प्रत्यय, गाहते गाहेते गाहन्ते, विगाहते विगाहेते विगाहन्ते। विगाहमानः, विगाहमानः इति प्रथमान्तं पदं, प्रथमान्तानि सर्वाणि पदानि रामनिष्ठानि, रामगतानि सन्ति। रामः विगाहमानः, किं विगाहमानः, शब्दगुणं। तर्कसङ्ग्रहं लिखितवन्तः, शब्दगुणकं, शब्दः, गुणः। आकाश इत्युक्ते किं भवति, स्काश। अहं मध्ये मध्ये अहं चर्चां करोमि, अनुषे अध्यापनमिति लक्ष्यं न अस्ति मम, अपि तु किं मम मुखे किम् आसीत् पदं, शब्दगुणकम् आकाशमिति। आकाश इति शब्दश्रवणमात्रेण आकाश इति स्कै, आकाश इति अवकाशः, आकाश इति स्पेस इति किं गृह्यते, प्रसंगानुगुणम् अर्थो गृहीतः। वस्तुतः यथा गगनार्थेपि प्रयुञ्ज्महे तदपि समीचीनं, परन्तु अत्र वस्तुतः अत्र आगत्य यदपि एतत् शून्यत्वम् अस्ति, अस्माकं हस्तसञ्चालं वयम् अत्र एवं कुर्मः, प्रवर्तामहे इति, कस्य महिमा वर्तते, आकाशस्य। यदि इदम् आकाशं मध्ये न भविष्यत्, वयं सर्वेपि जडपदार्थाः। इतस्ततः स्फुरणमात्रमपि अस्माकं स्पन्दनमात्रमपि कर्तुं न शक्यते स्म। अस्तु, शब्दगुणमिति साक्षादर्थः आकाशम्। गुणज्ञः, गुणम् अथवा गुणान् जानाति इति गुणज्ञः। गुणज्ञः प्रथमान्तपदं, प्रथमान्तपदम् इत्युक्ते कं प्रति, कस्य कृते, कस्य विशेषणं, हरिः। रामाभिधानः विगाहमानः गुणज्ञः, शब्दगुणः, शब्दगुणं विगाहमानः, केन विगाहमानः, विमानेन, विमानेन विगाहमानः। अथ आत्मनः शब्दगुणम्, आत्मनः शब्दगुणं, वस्तुतः आकाशं कस्य, आत्मनः। अथ आत्मनः शब्दगुणं गुणज्ञः। विगाहमानं, विगाहमानः रत्नाकरं वीक्ष्य स जायां रामाभिधानः हरिः। हरिः प्रथमान्तं पदं, हरिः विष्णु, रामः विष्णुरेव अवतार। किम् अभिधानः, रामाभिधान इत्यत्र कः समासः कर्तुं शक्यते, रामः अभिधानं यस्य स, अभिधानं नाम नाम, नेम, राम इति अभिधानं यस्य स रामाभिधानः। अतएव मया प्रश्नः कृतः, किम् अभिधानः, अभिधान शब्दः पुल्लिङ्गे नास्ति, परन्तु किम् अभिधान इत्यत्रापि बहुव्रीहि। किम् अभिधानं यस्य सः किम् अभिधानः, यदि स्त्री भवति किम् अभिधानं यस्या सा किम् अभिधाना इति भवति। अस्तु, पदं पश्यन्तु, किमपि पदम् अवशिष्टं तु नास्ति। पदं विवाहेन, शब्दगुणं पदमिति, शब्दगुणं पदं,
यतोहि वस्तुतस्तु सामान्य साहित्यिक दृष्ट्या तु एतद् अस्ति एव, परन्तु विष्णोः पदानि सहस्रशीर्षा इति सर्वं श्रुतमेव। अपि च यदि अत्र शब्दगुणं क्रियते, सामान्य पूजायां पश्यन्ति न ये सगुणपूजामपि न कुर्वन्ति, ञं रं लं वम् इति वायुतत्त्वम् आकाश इत्यादि सर्वं, तथैव विष्णोः सामान्य उक्तमपि साहित्यदर्पणेऽपि अन्यान्य शास्त्रेषु वदन्ति काव्यालापाश्च ये केचित् गीतकान्यानि च शब्दमूर्तिधरस्य ते विष्णुरक्षा महात्मनः। अस्य अभिप्रायः ज्ञातवान्, अन्यैः कदाचित् न पठितं स्यात् अथवा पठितमपि स्मृतौ नास्ति। अधिकम् औषधं तु न, ओवर्डोस् तु न भवति मम वचनेन। काव्या आलापाश्च ये केचित्, काव्यस्य आलापाः वार्ता विषयाः काव्यानि तद् सम्बद्धाः आलापाः, काव्यालापाश्च ये केचित् गीतकानि अखिलानि च, गीतकानि गीतानि यान्यपि अखिलानि च, अखिल इत्युक्ते सकलानि। अहम् अनन्तरं किञ्चित् पृच्छामि, अखिल निखिल सर्व सकल इति अन्तरं वर्तते, पर्यायवाचिषु शब्देष्वपि अन्तरं भवति। कस्मात् भवति? यथा टोटल, यथा ऑल, यथा एंटायर, यथा हॉल इति एकं पदं सर्वत्र प्रयोक्तुं शक्यते किम्? यथा यथा प्रसंगः परिवर्तते तथैव शब्दप्रयोगः अपि परिवर्तते। साहित्यिकाः अथवा ये मार्मिकाः भवन्ति, मीमांसकाः वाक्यविचारं कुर्वते, नैयायिकाः लम्बमानसरणिमाश्रित्य वाक्यानि विरचयन्ति। किं तेषां किं मनसि क्रूरता वर्तते? वस्तुतः नैयायिक शैली वैज्ञानिकी भवति। यथा कश्चित् वैज्ञानिकः स्वकीय प्रयोगशालायाम् एकमेकं तत्त्वमादाय तस्य सम्यक् विश्लेषणं करोति, तस्मात् नैयायिकाः रामः गृहं गच्छति, रामः इति एकवचने एकत्व विशिष्टः, गृहमिति कर्म वर्तते, पुनश्च एकत्व कर्म विशिष्ट इति, गच्छति इति गम धातु, गम धातोः तत्शैल्यां कः अर्थः? गमनानुकूल व्यापार अथवा संयोगानुकूल व्यापारः? संयोगः, संयोगानुकूलवत् एकं तत्त्वं यथा प्रवर्तमानम् अपरत्र स्पृशति तदा कः भवति? संयोगः। तथैव शब्दगुणं पदमिति, विगाहमानः शब्दगुणं पदं, विगाहमानः हरिः। किमभिधानः हरि? रामाभिधानः, अर्थात राम एव इति हरि। परन्तु हरि इत्यस्य प्रयोगे किं कारणं? शब्दगुणमिति उक्तं। शब्दगुण महिमा रामाभिधानत्वेन एव सम्यक् संगच्छते। संगच्छते इति कः अर्थः? संगच्छते। आत्मानं किञ्चित् कष्टे मा अनुभवन्तु। मम शैली ईदृशी वर्तते, कौतुकपूर्वकं संवादपूर्वकमेव किञ्चित् अध्ययनं स्यात् इति। संपूर्वक गम धातु आत्मनेपदी अथवा परस्मैपदी? गच्छति गच्छतः अथवा गच्छते गच्छेते? परस्मैपदी। परन्तु संगच्छते संपूर्वक गम धातु उभयथा प्रवर्तते। यदि संपूर्वक गम धातु समोगम्य ऋक्षिभ्याम् इति किञ्चित् सूत्रं वर्तते, तदनुगुणम् अकर्मकत्वेन वर्तते। संपूर्वक टू टैली, टू मैच। मम इदं वचनं तेन सह सम्यक् संगतं वर्तते। सुसंगता, टैली करना, मैच कर जाना, उपपत्ति हो जाना, बिल्कुल बराबर बैलेंस में हो जाना। टू बी इन द इक्विलिब्रियम इज इक्वल टू मीनिंग ऑफ संगच्छते इति आत्मनेपद प्रयोगः। परन्तु यदि परस्मैपद प्रयोगः भवति तदानीं सकर्मकः। गंगा यमुनां संगच्छति, गंगा कां संगच्छति? यमुनां संगच्छति। आचार्येण यदुक्तं तत्सर्वं संगच्छते। आचार्येण यदुक्तं तद्वचनं संगच्छते, अर्थात तत्वानुरूपं विषयानुरूपं तु सर्वम् अपि सुसंगतं वर्तते। मैच करोति, परस्परं टैली करोति, परस्परं संतुलितं वर्तते। वेल बैलेंस्ड इट मीन्स संगच्छते। संपूर्वक गम धातोः उभय प्रयोगे इदानीं सम्यक् आगतम्। अत्र स्थास्यति अथवा डिलीट भवति एक निमेषानन्तरमेव? सम्यक्
हाँ, अहं प्रायशः साहित्यिकभाषायां वदामि, अस्माकं विद्यार्थिनः अतीव श्रद्धावन्ताः भवन्ति, परन्तु तेरा तुझको अर्पण इति कृत्वा मागच्छन्तु। यद् सामान्यमात्रमपि यदि अधीतं वर्तते तद् मस्तिष्के अस्माकम् अवश्यं स्यादेव। अथ इति पूर्वकथा उत्तरम् अथवा अक्षरसर्गस्य प्रारम्भे आत्मनः पदं किम् आत्मनः पदं? शब्दगुणं किं कुर्वाणः? केन विगाहमानः? किं वीक्ष्य? रत्नाकरं किं कृत्वा? वीक्ष्य। तं प्रति? जायां प्रति। केवलं तत्रैव वचनं गच्छति अथवा उभयोरपि परस्परं वार्तालापः? उभयोरपि वार्तालापकृते किं पदं प्रयुक्तं? मिथः। मिथः इत्युक्ते अन्योन्यम्, अन्योन्यम् इत्युक्ते परस्परं। मिथः। उवाच हरिः उवाच, रामाभिधानः हरिः उवाच, रत्नाकरं वीक्ष्य। अर्थः अत्र निबद्धः। वीक्ष्य इति विश्लेषणं कथं क्रियते? वियुपसर्गः। सर्वेपि उत्तरं दद्युः, उत्तरदाने सर्वेपि सम्यक् उत्साहिताः भवन्तु इति। जृम्भा इत्यस्य व्यङ्ग्यार्थः भवति बोर हो गए हैं। उबासी लेने का अभिप्राय साहित्ये तो न केवलं शब्दमात्रेण चेष्टामात्रेण अपि ज्ञायते कः अभिप्रायः इति। स्पष्टम्? अस्तु। रत्नानाम् आकरः इति। हाँ, आकर इत्युक्ते निधानं, बृहत् भाण्डार सदृशम् इति। रत्नानाम् आकरः। एतदेव पदम् आदाय इममेव शब्दम् अधिकृत्य अहं किञ्चित् विषयानुगुणम् उक्तवान्। किम् उक्तवान्? 10 निमेषात् पूर्वं शब्दानां व्युत्पत्तिपक्षः, व्युत्पत्तिनिमित्तम् अपरं च प्रवृत्तिनिमित्तं। प्रतिशब्दमियं वार्ता। न केवलं संस्कृतस्य महिमविषये अपि एतत् जानन्तु। केवलं संस्कृतविषये अस्माकम् आचार्यैः भगवता पतञ्जलिना तथा विमर्शः कृतः वर्तते। संसारस्य कस्यापि भाषायाम् ईदृशी एव प्रवृत्तिः वर्तते। यथा शशि शब्दस्य अर्थः कः? प्रवृत्तः अथवा व्युत्पन्नः। व्युत्पत्तिपक्षे अथवा प्रवृत्तिपक्षे? प्रवृत्तिपक्षे। व्युत्पत्तिपक्षे कः अर्थः भवति? शश अस्य अस्ति इति शशि। यथा गुणः अस्य अस्ति इति गुणी, धनम् अस्य अस्ति इति धनी, दोषः अस्य अस्ति इति शास्त्रम् अस्य अस्ति इति। स्पष्टं? तथैव शश इति किम्? शशकः। साक्षात् तत्र शशकः वर्तते अथवा शशक सदृश किञ्चित् चिह्नं दृश्यते? चिह्नं दृश्यते। बाल्यकाले वयं मातामही मुखात् अथवा वृद्धजनानां ज्येष्ठजनानां मुखात् श्रुतवन्तः, अत्र चंद्रमध्ये एक कोई बूढ़ी माई चरखा चलाती है। प्रति प्रान्तं कदाचित् इयं कल्पना वर्तते। क्वचित् कश्यति अत्र शशकः वर्तते, कश्चित् कथयति अत्र वृद्धा वर्तते। वस्तुतः चन्द्रमध्ये यद् चिह्नं वर्तते, श्यामलं तत् चिह्नं वर्तते, तद्कृते इयं कल्पना। अत्र च शश अस्य अस्ति व्युत्पत्तिपक्षे किं भविष्यति? शश अस्य अस्ति अथवा अस्मिन् अस्ति इति शशि इति। रूढ योग रूढ इत्यादि शब्द विषये चन्द्रालोकादिषु ग्रन्थेषु अपि इयं चर्चा भूयसी कृता वर्तते। केचित् शश स्थाने मृग चिह्नं तत्र मन्यन्ते, मृगाङ्गः। परन्तु मृगाङ्क शब्दस्य प्रवृत्ति अभूत्। यथा शशि तथा मृगीति कथं उच्यते? अभिप्रायं ज्ञातवन्तः? शश अस्मिन् अस्ति इति शशि। शश शशि इत्यपि शशाङ्कः इत्यपि, परन्तु मृगाङ्कः मृगी इति किं भवितुं शक्नोति न वा? आत्मविश्वासपूर्वकम् उत्तरं दद्युः। भवितुं शक्नोति, परन्तु तस्य प्रवृत्तिः नास्ति।
अतएव शास्त्रे यदुक्तम् अस्माकं लोकव्यवहारे सामान्य भाषायां यदि प्रवृत्तिः वर्तते प्रवृत्तिपक्षः गरीयान् भवति। अपरञ्च इदानीं प्रश्नः कृतः रत्नाकरविषये प्रश्नः विपूर्वक ईक्ष धातुः वर्तते विथ इति अव्ययपदं वर्तते अथ आत्मनः आत्मन् शब्दस्य कस्यां विभक्तौ इदानीं मध्ये किमपि पदं तत्र अवशिष्टम् उवाच इति किं वर्तते? उवाच इति किं पदं वर्तते? क्रियापदं वर्तते। सर आप प्रियांश छात्रा अस्माकं कृते महता प्रमोदस्य अयम् अवसरः अस्ति यत् अस्माकं परिसरे प्रदेशस्य केन्द्रसर्वकारस्य च अनेके अधिकारिणः अत्र परिसरे सम्प्राप्ताः आसन्। एतेषामपि एतदेव उद्देश्यम् अस्ति अस्य परिसरस्य अथ च केन्द्रीय संस्कृत विश्वविद्यालयस्य समग्र विकासः कथं भवेत् इति। भवतां कृते जलस्य सौविध्यं, छात्रावासस्य सौविध्यं, प्रेक्षागारस्य सौविध्यं कथं वर्धेत एतदर्थं सर्वे आगताः सन्ति। अस्माकम् एते SDM महोदयाः सन्ति। एतेषामपि अभिलाषा अस्ति यत् अत्र यत् कार्यं प्रवर्तते तत् अस्माभिः द्रष्टव्यम्, अस्माभिरपि अग्रे भूत्वा सहयोगः कर्तव्यः। अतः ते सहसा आगताः सन्ति। अतः करतलध्वन्या एवमेव तत्र अस्माकं वीडियो महोदयाः अपि आगताः सन्ति। तेषाम् आगमनमितः प्रातः अपि अभूत्। एतेषामपि कार्यक्रमः आसीदेव, परञ्च जनानाम् आधिक्यात् तत् कार्यक्रमः अस्मिन् प्रकोष्ठे नाभूत्, अपि तु च प्रेक्षागारे अभूत् कार्यक्रमः। अधिकारिणः सन्ति, सर्वे सम्भूय अस्य परिसरस्य विकासार्थं प्रयत्नमानाः सन्ति। एतत् अस्माकं सौभाग्यं वर्तते। नो चेत् अधिकारिणः गच्छन्ति, अधिकारिणः सकाशम् एवं वदति भवान् मम अत्र आगत्य विकासं योजयति इति, परन्तु एते स्वतः तादृशाः प्रयत्नमानाः सन्ति यत् भवतां कृते परिसरस्य कृते इतोपि भूमिः कथं वर्धेत, कुत्र एषा भूमिः अस्ति यत् परिसराय दातुं शक्यते, जलस्य सौविध्यम् अचिरं भवेत्, अहर्निशं भवेत्, तत्सर्वं विद्युत् निरन्तरं प्रवर्तेत। एतदपि इदानीमेव दूरभाषेण सूचना कृता अस्ति यत् अस्मिन् परिसरे सततं विद्युत् भवेदेव, अस्मिन् परिसरे सततं जलं भवेदेव। ते एतद् अस्माकं सर्वेषां सौभाग्यं वर्तते, आगताः सन्ति। अतः आप महोदयान प्रार्थे मैं सबसे निवेदन करूंगा कि आप दो शब्द अपने मुख से और आपके मन में जो संस्कृत के और भारतीय संस्कृत के प्रति एक उदार है और हमारे परिसर के लिए, संस्कृत के लिए आप जो अपने भावना रखते हैं, आप। सबको मेरा नमस्ते। हमारे साथ बैठे सेंट्रल संस्कृत यूनिवर्सिटी के प्रिंसिपल और जितने भी यहाँ के अध्यापक हैं, तहसीलदार, बीडीओ और जो यहाँ पे मौजूद आज इस कार्यशाला में उपस्थित सभी बच्चों, आज मेरा यहाँ पे सेंट्रल संस्कृत यूनिवर्सिटी में आना हुआ और जो मैंने देखा कि यहाँ पे जिस तरह संस्कृत के प्रचार प्रसार को आगे बढ़ाया जा रहा है, जिस तरह उसके लिए सभी बहुत एक मोटिवेटेड तौर से लगे हुए हैं, चाहे वो प्रिंसिपल साहब हो, चाहे वो सभी यहाँ के टीचर्स हो या जो स्टाफ है, सभी बहुत एक मिशन के साथ संस्कृत को प्रमोट करने के लिए लगे हैं, भारतीय संस्कृति को प्रमोट करने के लिए लगे हैं। और मेरी आप सबसे यही इच्छा है, यही एक उम्मीद है कि आप सब लोग आगे जाके भारत की जो संस्कृति है, हमारी जो भाषाएं हैं, चाहे वो संस्कृत हो, हिंदी हो, डोगरी हो या जो भी हमारी मातृभाषा होती है, सभी भाषाओं का सम्मान करना और भारत की जो पुरातन परंपरा है जिसमें हमें वसुदेव कुटुंबकम की परंपरा हो
या अपने बड़ों का आदर सम्मान की परंपरा हो, या प्रकृति के साथ कैसे एक संभाव करके जीना है, प्रकृति को कैसे संरक्षण करना है, उसका जल हो, जो जीव जंतु हैं उन सब का, तो हम वो अपने जीवन में उसको आत्मसात करें, ना केवल उसको अपने पढ़ाई के लिए पढ़े बल्कि उन चीज़ों को आत्मसात करें। जैसे प्लास्टिक है, आजकल प्लास्टिक हमें पता है बहुत हानिकारक है, तो हम कोशिश करें अपने जीवन में कि कम से कम प्लास्टिक का यूज़ करेंगे। हम कोशिश करें कि कम से कम जो बाकी चीज़ें हैं जिससे एनवायरनमेंट को नुकसान होता है उसको कम से कम यूज़ करेंगे। और एक और चीज़ मैंने देखा कि जब छुट्टी वाला दिन होता है तो लाइब्रेरी भी बंद है या मैदान में भी बच्चे खेल भी नहीं रहे, तो हम कहाँ पे लगे होते हैं? हम यूजुअली अपने मोबाइल फ़ोन में इंस्टाग्राम पे, ट्विटर पे, यूट्यूब पे, फेसबुक पे रील्स का आजकल बहुत एक चलन हो गया है। तो अभी तो हमें क्षण भर के लिए वो एक मज़ा दे सकते हैं, हमें अच्छा लग सकता है उससे, लेकिन जिस तरह रील का कल्चर आगे बढ़ रहा है उससे हमें जो हमारी सोसाइटी के समाज है उनकी एक सोचने की क्षमता कम हो रही है, हमारा जो अटेंशन स्पैन है, जो पेशेंस है वो कम हो रहा है। तो मेरी आप सबसे यही इच्छा है कि हम फोन का जितना कम से कम है उतना प्रयोग करें और एक अच्छे इंसान बनने के लिए कार्यरत रहे। बहुत बहुत शुक्रिया। बहुत अच्छा लगा। आपने देखा कि अनभ्र वृष्टि रेबा, बिना बादल की तरह आपका आना हुआ। और मुझे कुमार संभव का वो प्रसंग स्मरण आ रहा है जब हिमालय के पास मुनि वृंद वहाँ पहुँचते हैं, जिसकी सूचना हिमालय को पहले नहीं थी। तो हिमालय स्वयं कहते हैं अपवर्षोदयम अपिमेघोदयम वर्षम अत और अपुष्प कुसुमोदया, इस तरह से बिना पुष्प के जैसे फल लग जाए, जिस तरह से बिना बादल की वर्षा हो जाए, उस तरह से आप महान व्यक्तियों का, ऋषियों का आना इस के लिए हमारे अभ्युन्नति का कारण है। ऐसे ही मैं अनुभव कर रहा हूँ। आपका कोई यहाँ कार्यक्रम नहीं था इस तरह सुनिश्चित, आपका अपना व्यक्तिगत कार्यक्रम था, लेकिन आप इस परिसर में जब आए तो परिसर के साथ आपका इतना लगाव था क्योंकि आप गवर्नर साहब के कार्यक्रम में आए थे और आपके मस्तिष्क में वो एक छवि थी संस्कृत के प्रति जो महामहिम गवर्नर साहब की को है, आपके प्रति भी वही छवि थी। आपने परिसर को एक एक करके निहारा है। क्या आपके जो जल के स्रोत है, आप तो हॉस्टल गए थे, तो एक अपनापन ही दर्शाता है। नहीं तो कोई अधिकारी आता है ऑफिस में बैठकर बातचीत करके निकल जाता है। तो ये जो अपनापन हमें आपसे मिला और आप मैम ने देखा कि आप जब तक हमारे परिसर में थे एक एक अधिकारी को आप फोन कर रहे थे कि इस परिसर के लिए आप क्या सुविधा उपलब्ध करा सकते हैं, हमारे जो व्यवस्था खराब है, अपद्रव्य है, उसको कैसे कचरे को लिया जा सकता है, उसके अधिकारी से फोन कर रहे हैं। यहाँ जल की व्यवस्था कैसे हो सकती है, उस अधिकारी से फोन कर रहे हैं। भूजल विभाग के वैज्ञानिकों को उन्होंने फोन किया, या परीक्षण कीजिए जल के स्रोत क्या है। बिजली विभाग को आपने फोन किया और यहाँ तहसीलदार मैडम है, बीडीओ साहब है, उन सभी उन्होंने परामर्श किया कि आप पता कीजिए कि यहाँ पर कहाँ पर भूमि है जो इस परिसर को दिया जा सकता है। ये तभी हो सकता है जब हृदय से किसी के प्रति समर्पण की भाव हो। तो ये लगता है कि हम सबका संस्कृति का, संस्कृत भाषा का और परिसर का अभ्युदय होगा आप सबके आने से। मैं बहुत बहुत आपका आभार और अभिनंदन करता हूँ कि यह परिसर आपका है, आपके प्रदेश में है और यहाँ से आपके गुणों को लेकर के हमारे ये बच्चे जब अलग अलग स्टेट में जाएंगे तो वो बताएंगे कि वहाँ के ऐसे अधिकारी थे जो स्वयं आकर के परिसर विकास के लिए चिंतन करते हैं। एक फिर से मैं ये सभी महानुभावों का मैं हार्दिक अभिनंदन करूँगा। महोदयानां सम्माननं श्रीमद्भगवद्गीतायाः संग्रहस्य पुस्तकमस्ति। महोदयः नाम नीतीश महोदयानां ये अस्माकं SDM सन्ति, अस्माकं डायरेक्टर महोदयाः सन्ति,
निर्देशक महोदयाः, सह निर्देशक महोदयाः, कपूर वर्याः, अस्माकं मोनिका शर्मा महोदयाः, अनन्तरम् अस्माकं सुनील महोदयः। जैसे आप बिना विचारे आए ऐसे ये बिना विचारे हो जाओ। नहीं होता है इसका। हमने कभी सोचा नहीं था क्या शॉर्ट ये बताऊं, अभी चर्चा के समय में कपूर सर कह रहे थे सर कि एमए इन भगवत गीता मुझे कैसे कर पाऊंगा मैं, अब डिस्टेंस में कैसे भगवत गीता करूंगा, वो थोड़ा सा हम लोगों को ये पुस्तक हम सबको हमें अपने कर्तव्य पथ पर ये पुस्तक हम सबको हमें अपने कर्तव्य पथ पर चलने के लिए मार्गदर्शक होगा। तो बहुत बहुत धन्यवाद सर। अस्तु कक्षा यथा चलत् तथा प्रवर्तता अचिरादेव अहमपि आगमिष्यामि। सन्निवेशः शेषः सन्ति तदनन्तरम् अस्तु एकं वा द्वयं वा यदपि भवति तदेव, यतोहि अत्र सर्वत्रापि कालिदासस्य वाणीं सर्वत्र सौन्दर्यछटा वर्तते। वैदेहि पश्यामलयाद्विभक्तं मत्सेतुना भेदिलमम्बुराशिं छायापथेनेव शरत्प्रसन्नम् आकाशमाविष्कृतचारुतारम्। एकवारं स्वयम् उच्चारयन्तु। वैदेहि पश्यामलयाद्विभक्तं मत्सेतुना भेदिलमम्बुराशिं छायापथेनेव शरत्प्रसन्नम् आकाशमाविष्कृतचारुतारम्। वैदेही संबोधन पदम। वैदेही कस्मात्? वैदेही सीता। कस्मात् सीता? वैदेही कथम? विदेहस्य पुत्री, यथा पर्वतपुत्री पर्वतस्य अपत्यमिति पार्वतः, तत्र पुत्री स्त्रियां किं? पार्वती। जनकस्य पुत्री इति मिथिला, जनपद मिथिला कारणाद् मैथिली। स्पष्टमेव। तथैव विदेहराजतनया पुत्री वर्तते अस्मादेव वैदेही। संबोधन पदे किं? ह्रस्व। वेदेहि हे सीते पश्य, अवलोकय। पश्य इति धातुः कः? दृश् एवं दृशि इति उपदेशावस्था, अनुबन्धलोपानन्तरं दृश् इति लोट् मध्यम एक पश्य। किं पश्य? अम्बुराशिं पश्य। अम्बुराशि इति समुद्रः, तम् अम्बुराशिं पश्य। कीदृशम् अम्बुराशिं पश्य? फेनिलं, फेनः, फेनं, फेना। सामान्य भाषायां फेन, यथा आंग्लपदं वर्तते न, अस्मादेव तत् फेन। यतोहि समुद्र यथा तरंगाणां परस्परं संघट्टनं भवति, तदानीं किञ्चित् झगझगायितमिव। संस्कृतपदं झक् झक् इति अव्ययपदं वर्तते इति झगझगायितं। तत्तुल्यं किञ्चिदपि सामान्य हिंदी भाषायाम् इति झाक् इति उच्यते। तथैव तत्र खण्डाः, फेनखण्डाः भवन्ति इति। तद्युक्तं यथा जटायुक्त जटिल,
परंतु जटिल शब्दस्य व्युत्पत्ति वर्तते जटायुक्तः भगवान् जटिलः, परंतु प्रवृत्ति कस्मिन् अर्थे कॉम्प्लिकेटेड एंड कॉम्प्लेक्स लक्षणा द्वारा वाच्यार्थे तु जटिलः जटाः सन्ति अस्य इति जटिलः, परंतु लक्षणा शक्ति द्वारा किम यतो हि यत्रापि अस्माकं कार्यं परस्परं विप्रतिपन्नं भवति अतीव दौर्विध्यापन्नं भवति तदुच्यते जटिलम्। इदानीं जटिल शब्दस्य साक्षात् अर्थस्तु नास्ति, लक्ष्यार्थः वर्तते कॉम्प्लिकेटेड अथवा किंचित् दुरूहम्। व्युत्पत्ति प्रवृत्ति पक्षे न केवलं साहित्य शास्त्रं साहित्यं न अपितु यत् किमपि शास्त्रं पठन्ति चेत् व्युत्पत्ति पक्षं प्रवृत्ति पक्षं च मनसि निधाय एव चिन्तनं प्रवर्तितव्यम्। अनेन अस्माकं चिन्तन बुद्धि द्वाराणि उत्तरोत्तरम् उद्घाटितानि भवन्ति। वेदे हि अम्बुराशिं पश्य, कीदृशम् अम्बुराशिं पश्य? राशि शब्दः एकलः अपि प्रयुज्यमानः पुल्लिङ्गे वा स्त्रियां वा? पुल्लिङ्गे। अयं राशि हिन्द्यां राशि होती, संस्कृते स्पष्टमेव यथा विधि शब्दः, यथा निधि शब्दः, यथा जलधि शब्दः, यथा उपाधि शब्दः, यथा उपधि शब्दः। उपधि शब्दः श्रुतः? अहं तदैव चिन्तयामि, अहं यद्यद् वदामि एवमेवं कुर्वन्ति, आनन्दपूर्वकं कुर्वन्ति। कस्मात् कुर्वन्ति? यतो हि मम प्रश्नः न भवति एवमेव। अस्तु अस्तु। उपधि शब्दः कपट अर्थे वर्तते। कपट विदधति सोपधि संधि दूषणानि किराते तथा उक्तं भावेन उपधि शब्दः। नवीन शब्दस्य कृते नित्यं स्वागतं कुर्वन्तु। ममापि अध्ययनम् अस्माकं गुरुभिरपि तथा उपदिश्यते स्म, ममापि तथा प्रवृत्तिः। अहम् अग्रे विद्यार्थिनः शिष्यानपि तथा उपदिशामि। शास्त्रं तु अस्माकं हस्ते वर्तते, यदापि एवम् उद्घाट्य द्रष्टुं शक्यते, परन्तु चर्चा द्वारा एकमपि पदं यदि नित्यं दैनिकम् एकं पदं संगृह्यते, एकस्यापि पदस्य नवीनस्य संग्रहः क्रियते, मासमात्रेण कति पदानि अस्माकम् अधिकृतानि? वर्षमात्रेण 65,300 इति। एकस्य शब्दस्य केवलम् एकस्मिन् वाक्ये प्रयोगः कर्तुं शक्यते, अथवा 10धा अथवा 100धा अथवा इतः उत्तरमपि। स्पष्टमेव। अतएव एकमपि पदम् अस्माकं तो तथा भ्रमः भवति, इतना मोटा ग्रंथ पढ़ेंगे, पढ़ना पड़ेगा, टाइम टेबल बनाएंगे, यू आर गोइंग थ्रू द डेल्टा एज। अस्माकमपि तथा वयः आसीत्। प्रतिदिनं ये संकल्पशालिनः श्रमिणः भवन्ति तेषां मते नहीं कल से टाइम टेबल बनेगा, एतादृशः विचारः आगच्छति न वा? दृढ़ संकल्पः कृतः, भगवान् मत्कृते शक्तिं ददातु, अहं समयसारिणीं निर्माणं करोमि इति। आहा, संकल्पपूर्वकम् उपविश्य समयसारिणी निर्मिता, दिनमेकं दिनद्वयं दिनत्रयम् अनन्तरम् अस्तु एतादृशी प्रवृत्तिः भवति। परन्तु तत्र अस्माकं संकल्पशक्तिरेव क्रियते। संकल्पशक्ति इत्युक्ते यथा गीतायाम् उक्तं, प्रायशः वदामि, श्रद्धावान् लभते ज्ञानं। श्रद्धायाः अर्थः प्रायशः जनाः कुर्वन्ति आदरं, सम्मानं, रिगार्ड्स्, प्रफाउण्ड्नेस् इत्येव कुर्वन्ति। श्रद्धायाः श्रद्धपूर्वक धा धातुः वर्तते, तस्य मनोविज्ञानानुसारं साइंटिफिकली एंड साइकोलॉजिकली तत् मीनिंग वर्तते कमिटमेंट। इदानीं कति अर्थसंयोगः? श्रद्धावान् लभते नाम ज्ञानं। सामान्य व्यवहारे तो श्रद्धा नाम आदरः, श्रद्धा नाम विश्वासपूर्वक निष्ठा इति स्यात्, तत्रापि अनुचितं नास्ति। परन्तु यदा अस्माकं चिन्तनं प्रारब्धे श्रद्धा शब्दस्य गहनं किञ्चित् तत्त्वं लब्धं खलु। इदानीं श्रद्धावान् लभते ज्ञानं, प्रायशः ये परम्परया आगच्छन्ति श्रद्धावानाः जी एवं करणेन ज्ञानं लभ्यते न। हृदयस्य द्वारं यावद् उद्घाटितं न भवति किमपि ज्ञानम् अन्तस्तात् न भवति, आत्मसात् कर्तुं न शक्यते। अतएव श्रद्धावान् यदापि गीताया वचनमिदम् अस्माकं भगवतः श्रीकृष्ण वचनं पठन्तु, श्रद्धावान् लभते ज्ञानम् इत्युक्ते संकल्पवान्। संकल्पवान् इति कमिटमेंट, संकल्प, सम्यक् कल्पः। कल्पो नाम विधि। विधि इत्युक्ते अव्यवस्थायामपि व्यवस्थाकरणं नाम कल्पत्वम्। That is not systematized, but we are going to that in system. तद् व्यवस्थां कर्तुं वयं प्रवृत्ताः स्म इति तद् कल्पः। कल्पः अपि कीदृशः? सम्यक् कल्पः, संकल्पः। सम्यक् शब्दस्य कः अर्थः? मेरी चर्चा में शामिल तो हैं कि मैं अकेला ही बोले जा रहा हूं? सम्यक् इत्युक्ते प्रायशः ठीक, उचित, राइट, प्रॉपर, एप्रोप्रिएट इत्येव गच्छति।
सम्यक इत्युक्ते अन्यून अनति प्रसक्त धर्मता नाम सम्यक्त्वम्। अन्यून अनति प्रसक्त संधि करके संधि विधाय लिखा अन्यूनादि सत अन्यूना अनति प्रसक्त धर्मत्वम नाम सम्यक्त्व। सम्यक अर्धककारत्व, सम्यक्त्व ना इतना कम और ना इतना ज्यादा, एज इट इज यथावद वर्तते। कंप्यूटर युगे तो संगणक युगे तो प्रायशः सम्यक् अहम उपमा द्वारा बोधयितुं शक्नोमि। अस्माकं किञ्चित् फाइल निर्मितं, फाइल नाम टैग कृतम्, अग्रिम क्रमे अग्रिम पर्याये यदा फाइल उद्घाटनीयं भवति एक बिंदु मात्रमपि यदि अधिकं भवति एरर अथवा ओके स्पष्टं। संगणक यंत्र कंप्यूटर मानव मस्तिष्केन निर्मितम् अथवा मानव मस्तिष्कं तेन निर्मितम्। यदि संगणकस्य अयं महिमा वर्तते तदानीम् अस्माकं महिमा कीदृशः वयं न जानीमः। वयं सर्वे कस्तूरी मृगाः। उपमा ज्ञाता? कस्तूरी, कस्तूरी का मृग जो फिर ढूंढे घास, सुगंध आगच्छति। भगवता अस्मभ्यं तादृशी शक्ति प्रदत्ता वर्तते, तादृशं वैभवं प्रदत्तं वर्तते, परन्तु वयं तद् ज्ञातुं सम्यक् अनुभवितुं न शक्नुमः। कस्मात्? व्यवस्था अन्तः नास्ति इति। एतत् सर्वेषां हस्ते तिष्ठति। कियन्ति कृत्यानि अत्र कर्तुं पारयन्ति? फोन, आउटगोइंग, इनकमिंग, फोटो क्लिक, फेसबुक, मीडिया, इंस्टा, एक्स अथवा इतोधिकं 10 वा अथवा 15 वा अथवा 20 कर्माणि जानन्ति इत उत्तरम्। सामान्य एंड्रॉइड मध्ये 7 लाख 1.5 लाख से ऊपर फंक्शन होते हैं। द हैंडसेट विच इज आवर हैंड अत्र किं जानन्ति खलु? ये तो टेक्नोलॉजीज जो होते हैं प्रविधि विशेषज्ञः जानीयुनाम् अस्तु तेषामपि, परन्तु न्यूनातिरिक्तम् अस्माकमपि ज्ञानं तु स्यादेव। अत्र एक्सेल शीट मध्ये कियन्ति कृत्यानि भवन्ति ते विद्यार्थिनः प्रतिभागिनः चिन्तयेयुः रघुवंश महाकाव्ये इदमपि आगच्छति। तस्मात् यतोहि मया बीजं तदेव गृहीतम्। अस्माकं ग्रन्थाः क्लिष्टाः न भवन्ति, अस्माकं चिन्तन सरणी अव्यवस्थिता भवति। एकवारम् एकत्र सिद्धः सर्वत्र प्रसिद्धः भवति खलु। एके साधे सब सधे सब साधे सर्वमेत अतएव मम अभिप्रायतो अहं जानामि स्वल्पीयान् कालः वर्तते। श्लोकम् एकं वा द्वयं वा अधिकाधिकं त्रयं कर्तुं शक्यते, एकमेव करोमि, परन्तु तथापि मम प्रयासः वर्तते अल्पीयसि अस्मिन् अनेहसि। अनेहसि इत्युक्ते काले पूर्वं न श्रुतः शब्दस्य अहं इयं मम शैली वर्तते। ज्ञाताः शब्दाः प्रयुज्यन्ते, एकं द्वयं वा शब्दम् अज्ञातमपि तथा ज्ञात्वा प्रयुनज्मि येन जिज्ञासा जागृयात्। अनेहस् इति वर्तते, अनेहसि, अनेहा शब्दकोशमेव वर्तते। अस्तु एकं वेदेहि पश्यामलयाद् विभक्तं मत्सेतुना फेनिलमम्बुराशिम् अम्बुराशिं पश्य कीदृशमम्बुराशिं फेनिलं पश्य किम् अस्ति तत् कीदृशं विभक्तं विभक्तमिति द्विधा विभक्तं विभाजनपूर्वकं विभागविषयीकृतम् इति न्यायशैल्यां वदामि। यथा पठितं पठनविषयीकृतम् इति पठितं, लिखितं लेखनविषयीकृतम् इति सामान्य भाषा वर्तते। सा विभक्तं वर्तते। आमलयाद्, मलय पर्वत, मलयाचल पर्वत दक्षिणप्रदेशेषु आमलयाद् आङ् इति यथा आसमुद्रक्षितीशानाम् आङ् प्रयोगः वर्तते, मूलरूपेण आङ् इति वर्तते, न इति अनुबन्धलोपः आसमुद्र। तक, अप टू, टिल, सीम इत्येषु अर्थेषु प्रयोगः भवति। परन्तु आङ् विषये भी कदाचित् आचार्यैः चर्चा भी कृता स्यात्। मर्यादा अभिधि इति अर्थद्वयं भवति। अस्मिन् विषये चर्चा जाता। कश्चित् मम कर्णौ तर्पयतु, कर्णामृतमहमपि वञ्चामि। का नाम मर्यादा, कश्च अभिविधिः? मर्यादा तेन विना मर्यादा, अर्थशः ज्ञातम्। अर्थशः इत्युक्ते यथा क्रमं कृत्वा कर्मशः तथैव अर्थं कृत्वा अर्थशः, नाम कृत्वा नामशः इति शस् प्रत्ययतद्धिते भवति। लक्ष्यं मम एतदेव, परन्तु अधिकाधिक शब्दानां प्रत्ययानां ज्ञानं स्यादिति तद्विषये वदामि।
मर्यादा तक इति भावे अप टू टिल मेरा साम्राज्य यहां तक है, उससे आगे वाले को भी टच करते हुए उस पॉइंट उस लिमिट को टच करने से इधर वाला उभय पक्षः एतद् मात्रं नाउ साइंटिफिक लैब मध्यम नयामि सर्वान् एतद् मात्र परिमितम् इति मर्यादा एतद् अभिव्याप्य तिष्ठति चेत् अभिविधि इदानीं सम्यक् अस्मिन् काले एव स्थितं भवति अथवा नित्यं सिद्धम् अत्र स्थितं तेरा तुझको अर्पण तो न कृत्वा गच्छन्ति अस्तु आमलयाद् विभक्तम् अर्थात मलयाचल पर्वताद इतः पूर्वं पूर्वं विभक्तं वर्तते उभयथापि एवं यथा समुद्र क्षेत्रं वर्तते तस्मिन् मध्ये किञ्चित् पर्वतीयम् अथवा वज्रादिकं किञ्चित् आगच्छति पाषाण बृहत् खण्डः आगच्छति चेत् तदानीं वस्तुतः विभक्तं न भवति परन्तु दूरात् कथं प्रतीयते इदम् इदं यथा अस्त्युत्तरस्यां दिशि इदं पद्यं तु सर्वे स्मरन्ति नापि स्मरन्ति चेत् जानन्ति नो चेत् ईशनमात्रं तु श्रुतवन्तः अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौ तोयनिधि पूर्व अपर वस्तुतः समुद्रद्वयं तु न भवति परन्तु अत्रत्य भागः पूर्वसमुद्र अत्रत्य भागः इति तथैव चर्चायामेव वेदे हि पश्य किं पश्य विभक्तं मत्सेतुना परन्तु आमलयात् पूर्वं वर्तते परन्तु समुद्रं विभक्तं कथं मत्सेतुना मत् मेरे मम मत् कृते प्रातिपदिक शब्दः कः प्रातिपदिक समझते हैं जानन्ति खलु ओरिजिनल वर्ड प्रातिपदिकम बिना विभक्ति वचनादि प्रयोगं विना यद प्रायशः हम विद्यार्थिनां वदामि पाणिनि फैक्ट्री मध्ये ताजा पदं प्रणीतम् इति तत् प्रातिपदिकम् इति विभक्ति प्रयोगः नास्ति वचन प्रयोगः नास्ति इति मूल पदं नाम प्रातिपदिकम् मूल प्रातिपदिकं किम् अस्मत् अस्मत् शब्दस्य यदा समासः भवति तदानीं षष्ठी समासे मत् इति युज्यते क्लियर एतदस्ति मत्सेतुना मत्सेतु मत् इति कथ अत्र वक्ता कः रामः इति मत् शब्देन कः अर्थः राम मत्सेतु इत्युक्ते रामसेतु रामसेतुः कः समुद्रमध्ये निर्मितः सेतु वानरादिभिः तत्साहाय्येन निर्मितः सेतु इति यदा समुद्रमध्ये सेतु निर्मितः तदानीं दूरात् समुद्रस्य दर्शनं कथं भवति विभक्तं मत्सेतुना सेतुना इति तृतीया कर्णे मत्सेतुना विभक्तं अम्बुराशिं कीदृशं फेनिलं कियत्पर्यन्तं वर्तते आमलयाद् मलय इत्युक्ते यथा हिमाचल हिम इति वक्तुं शक्यते हिमगिरि विन्ध्याचल अचल शब्दोऽपि कस्मिन् अर्थे पर्वतार्थे प्रवृत्तिपक्षेण व्युत्पत्तिपक्षेण अचल शब्दस्य अर्थः पर्वतः अहम अनुपदमेव सम्यक् परीक्षणं करोमि हेलो टेस्टिंग अहं पदे पदे करोमि अतः ध्यानेन अत्र तिष्ठन्तु अचल शब्दः व्युत्पत्ति द्वारा अथवा प्रवृत्ति द्वारा पर्वतार्थे प्रवृत्ति द्वारा यतोहि अहम् एतद् फोटो सेक्शन आसीत् एवम् अभूत् अहम् अचलः तिष्ठामि अहं पर्वतः किम् अत एव व्युत्पत्ति दृष्ट्या तु न चलति इति अतएव अचल इति प्रसिद्धि कस्मिन् अर्थे प्रवृत्ति नाम प्रसिद्धि प्रयुक्तिः प्रयोगः वर्तते अतएव आमलय मलयाचल पर्यन्तं विभक्तं अम्बुराशिं समुद्रं पश्य कीदृशं फेनिलं फेनिल शब्दस्य दृष्टान्तरूपेण मया किं पदं प्रयुक्तं एतत्तु अस्ति अर्थस्तु अस्ति अनेनैव विपदेशेन On the behalf of this excuse, अहम किम अन्यत् पद्यं दूसरा पद मुझे डालना था जिसको समझाया था जब मया अवबोधितम् आसीत् किम जटिल जटिल शब्दस्य अर्थद्वयं ज्ञातम् अस्तु पश्य देख लिया दृष्टम् अम्बुराशिं पश्य कीदृशम् अम्बुराशिं फेनिलम् अन्यच्च किं कृतं विभक्तं केन विभक्तं संपूर्ण शब्दाना एकमेकं सेतुना विभक्तं कस्य सेतुना विभक्तं मत् सेतुना अथवा मम सेतुना अग्रिम प्रश्ने आगच्छति मम इति पदार्थः
रामस्य मम इति रामस्य सेतुना मन निर्मितेन अथवा निर्मापितेन सेतुना। निर्मित शब्दः कुत्र गतः? शाकपार्थिवादि समासः। शाकप्रिय पार्थिवः इति शाकपार्थिवः, प्रिय शब्दस्य लोपः। वाच्यवाच उत्तरपदलोपस्य उपसंख्यानमिति तद् व्याकरण, ये व्याकरण नापि जानन्ति न तेपि अवश्यं स्वाध्यायबलेन तत् किञ्चित् किञ्चित् यथा भोजनं कुर्वन्ति सर्वे किम् एकशाकेन तुष्यन्ति। अस्माकं नियमः षड्रसोपेतं पुञ्जीत नित्यं गृहेपि सामान्य चर्चासु व्यवस्थायामपि षड्रसोपेतम् उष्ण किञ्च मधुरं स्यात्, अम्लं स्यात्, तिक्तं स्यात्, तत् यदि उपभुज्यते अस्माकं मानसिकी स्थितिः, अस्माकं शारीरिकं बलं च अतीव समृद्धं भवति इति। अस्तु, प्रथमं वैदेही पश्या मलया विभक्तं मध्ये पूर्वार्धे तु नास्ति कष्टम्। अस्तु, छायापथेनेव शरत् प्रसन्नम् आकाशमाविष्कृतचारुतारवत् उपमा प्रदीयते। समुद्रस्य उपमा दीयते यथा आकाशं पश्य। समुद्र मध्ये फेनभङ्गः वर्तन्ते, आकाश मध्ये तारा। स्पष्टमेव। उपमादाने साधारणधर्मः आगतः। साधारण शब्दस्य को अर्थः? साधारणं नाम सामान्यं, साधारणं नाम सिंपल, साधारणं नाम ऑर्डिनरी, साधारणं नाम कॉमन। हिंदी प्रभावेन साधारण शब्दस्य अर्थः कः गृह्यते? वेरी सिंपल इज इक्वल टू साधारण, परंतु मूल अर्थः साधारणम् अत्रापि अस्ति तत्रापि अस्ति, सामान्यं नाम अथवा कॉमन अथवा अतएव चंद्र सौंदर्यं वर्तते मुखेपि वर्तते। यदि वाच्यार्थः गृह्यते इयं चंद्रमुखी साक्षात् तत् एतद् कर्तयित्वा चंद्रः युज्यते भूत प्रेत इति जनाः भयेन पलायन्ते खलु, परंतु तत्र साधारण धर्मः कः? यथा चंद्रं दृष्ट्वा अस्माकं नयनः निर्वाणं, नयनः सुखं प्राप्यते, मनसि काचन शान्तिः अनुभूयते, अन्य आह्लादः जन्यते। एतत् उदाहरणमात्रेण उक्तवान्। तथैव जब दर्शने तथा व्यक्ति साधारण धर्मः वर्तते। अतएव चारुतारम् आविष्कृत चारुतारम्, आविष्कृत प्रकटिताः चारु सुंदर ताराः तारकाः यस्मिन् इति तादृशम् आकाशं समुद्रम् उपमा किम् अस्ति? उपमेयं किं? समुद्रं। समुद्रम् उपमेयम् इति द्वितीयान्तम्, उपमेय पदार्थः अत्र समुद्रः, उपमानं किम्? आकाशः। कीदृशम् आकाशम्? आविष्कृत चारुतारम्। यतो हि पूर्णोपमा कृते यथा अत्र फेनभङ्गः वर्तन्ते तथा तत्र तारकाः। शरत् प्रसन्नं, शरत् वस्तुतस्तु स्वच्छ आकाश, स्वच्छम् आकाशं तु भवत्येव, किन्तु शरत् ऋतौ आकाशस्य व्हाइट ब्राइटनेस इति किञ्चित् अधिकं प्रवर्तते। अनुभवन्ति सर्वे? यथा अद्यत्वेपि तथैव शरत् प्रसन्नं। साहित्यतः शरदिन्दु सुन्दर रुचि, इन्दु सुन्दर रुचि इति वक्तुं न शक्यते स्म। शरदिन्दु इति किञ्चित् वैशिष्ट्यम् अतिशयं द्योतयितुं तत्र शरत् प्रसन्नं आकाशं। प्रसन्न शब्दस्य प्रसादः स्वच्छता, ब्राइटनेस कृते भी प्रसन्न शब्दः वर्तते, मनस्य आह्लाद कृते भी प्रसन्न शब्दः वर्तते, वेरी क्लियर कृते भी प्रसन्न शब्दः भवति। प्रसादः, प्रसादस्तु प्रसन्नता कोशवाक्ये। छायापथेनेव, छायापथ, छायापथं वस्तुतः अत्र यथा ग्रीनविच लाइन मध्ये भूमध्य रेखा विशेषणवन्तः वस्तुतः न भवति, किन्तु लोकस्य विश्वस्य व्यवहारः प्रवर्तते। अतएव छायापथ वस्तुतः न भवतु, परन्तु तत्र भागमात्रेण किञ्चित् तिर्यक स्थितिः यद् दृश्यते तारकेषु तारकासु तत्र कृते छायापथः। छायापथेन, छायापथेन इति तृतीयान्तम्। उपमेय प्रकरणे, उपमेय वाक्ये तृतीयान्तपदं किम् आगतम्? मत् सेतुना। विभक्तं, विभक्तं तत्रापि तत्रापि। आकाशं चारुतारं, चारुतार आविष्कृत चारुतारम् आकाशं कीदृशं विभक्तं वर्तते? तत्र समुद्रं विभक्तं कं पश्य? मत् सेतुना विभक्तं, अत्र छायापथेन सम्यक् पश्यति। उपमालङ्कार, उपमा केवलम् अलङ्कारमात्रस्य अत्र अवबोधः अथवा तत् सौन्दर्यम् अनुभूतं कालिदासेन यदा अत्र अभिप्रेतम्। अस्तु, छायापथेन, पथेन इति का विभक्ति? तृतीया। पथ इति मूल शब्दः, प्रातिपदिक शब्दः कः वर्तते? पथिन शब्दः कथं प्रवर्तते? पन्था पन्थानौ। अत्र रामवत् कस्मात् प्रयुक्तम्?
समासेन समासवचात् समासेन किं परिवर्तनं जातम् लिंग परिवर्तनं न समासान्त अच् प्रत्यय ऋक्पुरब्धोपथामालक्ष्ये इति किञ्चित् सूत्रं वर्तते अन् इति टी लोपः भवति अनन्तरं च अकारान्त शब्दवत् प्रवृत्तिः भवति अतएव यदि पथ पथिन् शब्दः यदि समस्तं क्रियते तदानीम् अकारान्तः भवति राजपथः मत्पथः स्पष्टमेव आकाशपथः छायापथः इति तादृशम् एतावत् मात्रमेव यद्यपि मम तृप्तिः नास्ति तथापि किञ्चित् मम लक्ष्यम् एतदवश्यमेतदभूत् एकशब्दव्यपदेशेन अत एव किं वदन्ति ते एकः शब्दः सुप्रयुक्तः सम्यक् ज्ञातः